कणत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप् प्यसुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनया तुरीय भ्रमयसि परब्रह्म महिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णे जनजलम् प्रकृत्यामोकानामपि च कविता मुखकमलताम्बूलरसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यम् शिथिलयतिरम्येण वपुषा चिरञ्जीवन् पितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवस सुधासुतेश्चन्द्रोपलजलवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननिवाचां स्तुतिरियम् <śles> శాంతి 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 ఇంతటితో సౌందర్యలహరిలోని వంద శ్లోకాలు సంపూర్ణమవుతున్నాయి ఇక తర్వాతి ప్రక్షిప్తమైనటువంటి మూడు ప్రముఖ శ్లోకాలని తర్వాతి భాగంలో వినబోతూ ఉన్నాము సర్వం శ్రీదేవి చరణార్పితము